श्रीगुरुभ्यो नमः। स्वागतं सर्वेभ्यः। पूर्वस्मिन् पाठे अस्माभिः यत्रार्थशब्दो वा इतीयं कारिका समापिता। तत्रस्थाः विशेषविचाराः अपि अस्माभिः दृष्टाः। इतः परम् आनन्दवर्धनः एकैकशः ध्वनिविरोधवादानां खण्डनं करोति। तत्र प्रथमतया अभाववादिनां मतखण्डनम्। अस्माभिः आदौ एव दृष्टं ध्वनिः नास्ति इति ये वदन्ति अभाववादिनः, तेषां मतं। तत्रापि त्रयः विकल्पाः ये सन्ति तेपि अस्माभिः दृष्टाः। तथापि मूलग्रन्थपाठानुसारं वयं तदिदानीं पश्यामः। आनन्दवर्धनाचार्यः लिखति यत् अनेन वाच्यवाचकचारुत्वहेतुभ्यः उपमादिभ्यः अनुप्रासादिभ्यश्च विभक्तो ध्वनेर्विषय इति दर्शितम्। प्रथमे अभाववादिनः विद्वांसः अलङ्कारगुणवृत्तिरीतिभ्यः भिन्नं काव्ये चमत्कारकारकं ध्वनिनामकं किञ्चिदपि नवीनं वस्तु न स्वीकुर्वन्ति। तान् तूष्णीं कर्तुम् आचार्य आनन्दवर्धनः अनेकैः उदाहरणैः प्रमाणीकृतवान् यत् वाच्यवाचकयोः व्यङ्ग्यव्यञ्जकयोश्च कदाचिदपि साम्यं न भवति इति। किञ्च वाच्यात् ध्वनिः दूरं विभेदवान् भवति। अस्यां स्थितौ व्यङ्ग्यार्थस्य भूमिकायाम् आगत्य वाच्यार्थः चमत्कारोत्पादने सक्षमः नैव भविष्यति। अत्र प्रसङ्गे तेन अनेकानि उदाहरणानि उपस्थापितानि। किञ्चित् सङ्केतमात्रं पश्यामः। मूलग्रन्थे वर्तते यत् कदाचित् वाच्यार्थे विधिरूपे स्थिते व्यङ्ग्यार्थः निषेधरूपः भवति इति। तस्य उदाहरणमस्ति भ्रमधार्मिकविश्रब्दः स शुनकोद्यमारितस्तेन गोदानदी कच्छकुञ्जवासिना द्रप्तसिंहेन। अत्र कुसुमानि अवचेतुं गोदावरीतीरस्थं कुञ्जं प्रति गच्छन्तं धार्मिकपुरुषं वीक्ष्य काचन पुंश्चली स्व अभिसारविघ्नं रहस्यभेदं वा आशङ्कमाना तं भीषयितुं वदति। अत्र त्रासकारणस्य कुक्कुरस्य विनाशोपस्थापनेन भ्रमणविधिः वाच्यः। किन्तु सः श्वा केनचित् सिंहेन हतः इति पुंश्चली वचनवैशिष्ट्येन भ्रमणनिषेधः वस्तुरूपः व्यङ्ग्यः। तस्याः वचनवैशिष्ट्यमेव अत्र मूलम्। एवम् अत्र वाच्यव्यङ्ग्ययोः भेदः स्फुटः वर्तते। व्यङ्ग्यस्य चमत्कारितया स्फुटं वाच्यात् भिन्नः वस्तुध्वनिः अत्र तिष्ठति। अपि च विधिनिषेधात्मनोः अर्थयोः ऐक्यं न सम्भवति। द्वितीयम् उदाहरणमस्ति कदाचित् प्रतिषेधरूपे वाच्यार्थे व्यङ्ग्यार्थः विधिरूपः भवति। उदाहरणं श्वश्रूरत्र निमज्जति अत्राहं दिवस एव प्रलोकय मा पथिक रात्र्यन्धक शय्यायामावयोर्माङ्क्षीः। अत्र रात्रिनिवासस्य इच्छया आगतं पथिकं प्रति काचित् प्रोषितपथिका, नाम यस्याः पतिः गृहात् दूरं गतवान् अस्ति, सा कथयति, हे रात्र्यन्धक पान्थ, अस्मिन् स्थाने मत्पतिजननी नाम श्वश्रूः निमज्जति। निमज्जति इति शब्दस्य केवलं शेते इति शब्दः न प्रयुक्तः, निमज्जति इति शब्दः प्रयुक्तः। नाम
सा जरया आक्रान्ता वर्तते। अतः आधिक्येन जरायाः आधिक्येन निश्चेतनं शेते। अत्र नाम अन्यं प्रदेशं दर्शयित्वा वदति अत्र तदितरस्थाने अहं स्वपामि। दिवसकं दिनकाले एव प्रलोकय। रात्र्यन्धकतया आवयोः नाम मम श्वश्रुवाः च शय्यायां पर्यङ्के मा माङ्क्षीः निस्संज्ञः भूत्वा मा पत। अत्र शय्यायां निपतनस्य निषेधः वाच्यः अस्ति, किन्तु वाक्याशयः तदेकशय्यानिपतनविधानरूपः। नाम मम शय्यां प्रत्येव आगच्छ इति विधिरूपः। तेन अत्रापि वाच्यात् भिन्नः वस्तुरूपध्वनिः। शय्यापतनरूपस्य प्रवृत्तिपरकार्थस्य व्यङ्ग्यार्थस्य निषेधरूपेण मुख्यार्थेन सह कदाचित् सम्बन्धः नैव तिष्ठति। एवमेव ध्वन्यालोककारः पृथक् पृथक् अन्यान्यपि उदाहरणानि प्रस्तुत्य सर्वत्र इदमेव प्रमाणीकृतवान् अस्ति यत् वाच्यार्थतः व्यङ्ग्यार्थः भिन्न एव भवति इति। पूर्वं दृष्टम् अस्माभिः, सर्वाणि उदाहरणानि दृष्टानि। अत्र सर्वेषां साङ्गोपाङ्गदर्शनं तु अत्र न क्रियते, पूर्वं दृष्टमिति हेतोः। क्वचित् वाच्ये विधिरूपे व्यङ्ग्यार्थः अनुभयरूपः भवति, अर्थात् तस्मिन् व्यङ्ग्यार्थे विधिनिषेधरूपार्थतः भिन्नप्रकारः एव अर्थः व्यञ्जितः भवति। व्रज मम एव एकस्याः इत्यादौ श्लोके तद् स्पष्टमस्ति। कदाचित् वाच्ये निषेधरूपे सति व्यङ्ग्यार्थः अनुभयरूपः भवति। कदाचित् वाच्यव्यङ्ग्ययोः विभेदः भिन्नविषयत्वेनापि भवति। अर्थात् वाच्यार्थः यं जनमाश्रित्य तिष्ठति, व्यङ्ग्यार्थः तद् भिन्नं जनमाश्रित्य अवस्थितो भवति। एतत् विस्पष्टार्थं विशेषेण स्पष्टतां सम्पादयितुं ग्रन्थकारेण लिखितम्। एवं लिखितं, कस्य वा न भवति रोषो दृष्ट्वा प्रियाया सवर्णमदरम् सभ्रमरपद्माघ्रायिणि वारितवामे सहस्व इदानीम्। अत्र नायिकां प्रति तत्सख्या उक्तिः इयं, मया निवारिता अपि त्वं भ्रमरतुल्यं भ्रमरयुक्तं पद्मम् अजिघ्रः, तेन भ्रमरदंशनात् तवाधरे व्रणः सञ्जातोऽस्ति। अद्य तु व्रणं दृष्ट्वा त्वत्पत्युः तव पत्युः रोषः स्वाभाविक एव अस्ति। अस्मिन् पद्ये वाच्यार्थः स एव, कस्य वा न भवति रोषो इत्यादि वाच्यार्थः स एव, किन्तु व्यङ्ग्यार्थः भिन्नभिन्नविषयत्वेन विभिन्नप्रकारकः भविष्यति। पतिविषये व्यङ्ग्यार्थः भविष्यति, इयं मत्सखी भवद्दोषस्य भवतः रोषस्य पात्रम्, इयं न, यतोहि अस्याः अधरे दृश्यमानः व्रणः अन्यथा शङ्कनीयः नास्ति, अपि तु भ्रमरदंशोत्पन्न एव। एवमेव प्रतिवेशी सपत्न्यादिविषयका अपि अनेके व्यङ्ग्यार्थाः अस्मात् उत्पन्नाः भवितुमर्हन्ति। अस्मिन् विषये इतोपि अनेके विचाराः सन्ति, तत्सर्वं वयम् अग्रिमपाठे पश्यामः।